నా దగ్గర అన్ని ఫొటోస్ ఉన్నాయి, అందరూ తీశానండి. ఆయన ఒక్కటే మీ దగ్గర ఉంది, శ్రీపాద్ గారు సింగిల్గా చెప్పారు అదొకటి. ఏకధర్మ విశిష్ట ధర్మ్యం కల్పించ అపర ధర్మ విశిష్ట ధర్మ నవతి ఇది వ్యతిరేకమైన నియమేన తస్మాత్ ఉభయ ధర్మ ప్రకారः ఉభయ ధర్మ విశేషతः एव क्रोधः भवति अत्र विचारः किं विचारः भवति अस्तु नानाविधि अस्ति विष्णुत्व प्रकारः बोधः भवता तद् पुष्पोदकस्यापि चन्द्रे सूर्ये शुक्रस्तु तदुत्तरात् एवं चन्द्रत्व प्रकारः भवता आस्तां इत्युक्तौ पुनः समाधानं सत्यम् एकं पुष्पं विष्णु एवं नाकरे मेघा भिन्ना भिन्ना शक्तिः अस्ति अतः शक्तिभेदः अस्ति चन्द्रे सूर्ये च पुष्पमण्डलस्य एका एव शक्तिः अस्ति शक्तिभेदः नास्ति इत्यतः हरितः नानाकरस्तु अस्य तस्य वर्णयितुं शक्यते इति समाधानं तथापि अवच्छेदभेदेन अवच्छेदभेदः वक्तव्यः अवच्छेदभेदेन शक्तिभेदः वक्तव्यः अतः शरीरांशेन चन्द्रतो सूर्ये धर्मभेदः वर्तते अतः तत्र विज्ञानशक्तिः एका एव वक्तुं शक्यते यदि अवच्छेदभेदेन शक्तिभेदः नास्ति इत्युच्यते हरिवरस्यापि नानात्वं स्यात् इति प्रधानः तत्र शक्तिः अतिरिक्ता इदं समाधानम् अस्तु पर्याप्तिः पुष्पमण्डलस्य चन्द्रे सूर्ये शक्तिः अस्ति शक्तिरांशेन पर्याप्तिः उभयत्र स्वीक्रियते
संदर्भ सूर्यत्व उभयत्व पर्याप्त शेकिरामचंद्रतावगाहि स्थितिनाम उभय प्रकार शास्त्र उभय प्रयोगम इति अंगीक्रियते प्रश्नोत्तरात् एकादशस्थितिग्रहणाति अतः तस्मात् उभय प्रकारकः एव भवतः हरियात्मदस्तरेषु हरिवरं विष्णुप्राणसंवेशकम् इति न विष्णुत्वपर्याप्तशक्तिरामचंद्रतावगाहि शेकिग्रहणात् प्रवर्तते तस्मात् तत्र केवलं विष्णुत्वप्रकारकः भवति इति उक्तवैलक्षण्यमस्ति सः हरिवरं कृष्णोत्तरस्य नानार्थमस्ति एवं शेकिरामचंद्रस्य शक्तिभेदः शक्तिभेदः विष्णुत्वस्तरे वर्तते कृष्णोत्तरस्तरे नास्ति चंद्रत्व सूर्यत्व उभयत्व पर्याप्तया आवश्यकता काल आवश्यकता युक्त शक्यता कार्यस्थितिना श्रीराम चंद्राय स्तुति पर्याप्तिः चंद्र सूर्य उभयत्व पर्याप्त चंद्रत्व सूर्यत्व उभयत्व शक्यता चंद्रत्वे सूर्यत्वे एवं उभयत्वे चक्षुधर्मसु चंद्र सूर्य उभयत्व शक्तिता केवलं विष्णु प्रदान विष्णु आता विश्वोत्तरात् वेदया उभयप्रकारबोधाय भवति यतः तत्र उभयप्रकारबोधाय यस्मात् तत्र केवलं सर्वतो पर्याप्तावश्यकता शक्यतावगाहि ज्ञानं न भवति तस्मात् विश्वोत्तरात् केवलं नास्ति इति तत्र एवं कार्यकर्ता आवश्यकताव्याख्यानाय सर्वं अतः प्रश्नः भवति आवश्यकताग्रहणान् धर्मविशेषविशेषणादिविशेषणादिषु पापधर्मेषु आवश्यकताव्याख्यातिः वर्तते उच्यते नाम उदाहरणाय महानसीयो नास्ति इति एकः भावः तादृशाभावे प्रतियोगिता महानसीये प्रतियोगितावसरं महानसीयत्वं बन्धन् नास्ति तदभावः
तादृशः प्रतियोगिता नौ प्रतियोगितादिकं मन्यत्वमेव भवति अस्मात् आभ्यां यदाभ्यां अभावाभ्यां मानसिक प्रबन्धप्रत्याकालस्य प्रतियोगितायाः अभावः यतः मानसिको नास्ति इत्यत्र बन्धे न भासते यतः बन्धित्वे प्रतियोगितास्य अतः धर्मेषु विशेषतावर्णेषु एव धर्मेषु आवश्यकतायां विरुद्धव्यम् अत्र तु चन्द्रे विद्यमाना स्थितिः तस्याः सर्वं सन्दर्भं भवितः सूर्यत्वं कथं भवतः अतः भवान् चन्द्रत्वं सूर्यत्वं उभयत्वपर्याप्तावश्यकताः ज्ञानम् इति प्रयोजनं जीवने शक्यते अतः एतादृशं नवनयं शक्यते इति आक्षेपः एवं समग्रस्य विषये आशयः अतएव महानस्य नास्ति इत्यभावस्य महानस्य नास्ति इत्यभावस्य इदमेव शिल्पकरणम् इति वदन्तु तत्रापि घटपूर्वस्तः इति अभावः अयम् अस्य कः भागः घटत्वपर्याप्त आवश्यकता प्रतिनिधिकाः अत्र कथम् अत्र प्रदेशस्य वर्तते प्रतियोगितायै घटे वर्तते परस्परे समवश्यकताया भेदोत्तरं क्रियते इति चेत् तत्र किं वदन्ति इत्युक्तौ यत्र यासुद्धवृत्तिधर्मधर्मतावच्छेदतया धर्मज्ञाने कारणं तत्र विभिन्नाधिकवृत्तिषु कालधर्मेषु आवश्यकताया क्रियते धर्मसहाय इत्यत्रैव व्यासदेवधर्मः प्रतियोगिता व्यासदेवधर्मः धर्मजागृतं भवति तत्र प्रतियोगितावच्छेदम् उभयत्वम् व्यासदेवधर्मः तादृश व्यासदेवधर्मः धर्मी खरवः धर्मजागृततया भावमानौ घटत्ववदत्तौ तयोः भिन्नाधिकरणवृत्तिनः अपि तेषु आवश्यकताया क्रियते ततः परब्रह्मणः इति प्रतीतिरूपाधारे सर्वत्रापि विभिन्नाधिकरणवृत्तिनः सूर्यत्वयोः अपि उभयत्वधर्मितावश्यकतया भानात् तयोः अपि आवश्यकताया तयोः अपि आवश्यकताया क्रियते तेन चन्द्रत्वसूर्यत्व उभयत्वपर्याप्तावश्यकताः इति वर्णयितुं शक्यते अहं वदामि स्पष्टमेव भाति अतः एतादृश एवं रीत्या यथा धर्मसहायेन प्रतिपादनं तत्रापि चन्द्रत्वसूर्यत्व उभयत्वपर्याप्तावश्यकताः ज्ञानं सम्पादयितुं शक्यते पुनः तत्र विरोधः क्रियते आकाशस्य उभयत्वं तर्हि तद्भयत्वं किं विशेषतया भासते अथवा उपलक्षणतया भासते इति विचारः अभावस्तरेषु प्रत्येकपुरुषौ धर्माणां उपलक्षणतया नाङ्गीक्रियते येन अन्तर्सिद्धः स्यात् अतः तत्र समेषां विशेषतया भाति शाकवस्तरेषु उभयत्वस्य उपलक्षणतया भावस्तु इति चेत् तत्रास्य क्लेशः घटः इति विशिष्टघटस्य कलात्मकभास्य अतः उभयत्वस्यापि प्रकार विशेषतया एव भावम् इति क्रियते यथा गौ इत्यत्र प्राकृतिकादेव विद्युत्संख्यायाः भावं भवति तदनन्तरं विश्वतत्त्वौ इत्यत्र प्राकृतिकादेव विद्युत्विशिष्टस्य सर्वसूर्ययोः बोधः भवति तत्र प्रत्ययः आत्माज्ञानं क्रियते इति एकः विशेषः अग्रिमविषयः पुनः तत्र उभयत्वम् एव नाकारार्थकं वर्तते शुद्ध उभयत्वं धर्मः भवति अतः किमर्थं उदाहरणाय धर्मसहायेन अभावोच्चेतावश्यकम् उभयत्वं शुद्ध उभयत्वं धर्मः भवति अतः किमर्थं सामाजिकलक्षणेन घटत्व पटत्व विशिष्ट उभयत्वे चित्तदासदाया
उत्तरीत्यादौ प्रतियोगितावसरस्य आवश्यकतया घटकव्यवस्था तदवत्र भावना इत्युक्तौ उभयत्वं विशिष्टम् उभयत्वम् उभयत्वं प्रतियोगितावसरस्य उभयत्वं सामान्यतः विशिष्टम् उभयत्वम् उभयत्वे सामाजिक संबंधेन घटत्ववस्तु इति सामाजिक संबंधः सहाय्येन साकार उद्योगाचरणोपि इत्युक्तौ उभयत्वं तदर्थः शुद्धो भयत्वं शुद्धो भयत्वं धर्मः अतः सामानाधिकरणसम्बन्धेन घटत्व पटत्व विशिष्ट भयत्वं प्रतियोगितावसरम् उच्यते घटपटान्तर्भावेन
सामानाधिकरण संबंधं धर्मदृष्टो भेदम् इत्येव वक्तव्यम्। సభ నడుస్తుంది. స్వామి మధ్యలో కూర్చుంటారు. ఇద్దరు ముందు కూర్చుంటారు. అడుగుదాం అయ్యాక వేద్దామని వేద్దాం. స్వామివారు అనుష్ఠానం చేసుకుంటారు. అనుష్ఠానానికి వస్తారు, ఇక్కడికి వస్తారు తెలియదు. వస్తున్నారు, కిందికైతే వస్తున్నారు. प्रकृत्या एव उभयत्व विशिष्टस्य होता प्रकृत्या एव उभयत्व विशिष्ट संगतुल्यो होता इति स्पष्टः प्रकृत्यांशः उभयत्व होता यथा पुष्पवन्तरस्य जन्मसूर्य उभयोः होता चंद्रत्व सूर्यत्व उभयत्व रूप धर्म त्रय विशिष्टस्य होता इति उक्तः
भान अस्ति
तृतीयः नावन्दिके ज्ञानशक्तिज्ञानात् उभयप्रकारज्ञानाय भवति इति प्रश्नः आपत्तु शक्तिभ्रमज्ञाति न सूर्यचन्द्रविषये ज्ञानं भवतु तत्त्वमतः इति ज्ञानं तद् एकदेशनाय ज्ञानं भवतु एकदेश शक्तिभ्रमणाय एवम् एकसमुत्तरान्तः भवति इति शङ्का भवति तदा समानम् उच्यते तत्र उभयप्रकारज्ञानम् इति समाधीयते पूर्वं तु शक्तिदायकः इदानीं तु ज्ञानत्वपर्याप्तः इति अस्मिन् पदे विचारः क्रियते सिद्धान्ते मम मतः न उपयुज्यते सिद्धान्तस्तु तत्र अस्माकं पुष्पं सूर्यत्वांशविषयक चन्द्रत्वांशविषयको भवतु इति सिद्धान्तः भवति अस्मात् पदात् गायमानां दोषः उभयप्रकारः भवति अत्र एकांशमादाय ब्रह्मज्ञानवलयं अत्र बोधत्वपर्याप्ते स्वीक्रियते पुष्पपदात् चन्द्रसूर्य उभयविषयको भवतु इति स्थितिः तत्र चन्द्रसूर्यविषयक बोधत्वपर्याप्ताय आवश्यकता तादृशज्ञानं प्रवर्तकं स्वीक्रियते पुष्पपदात् चन्द्रत्वांशविषयक सूर्यत्वांशविषयको भवतु इति स्थितिः तत्र बोधे चन्द्रत्वांशविषयकत्वं सूर्यत्वांशविषयकत्वम् अतः तादृश उभयविषयकबोधः विलक्षणः तादृशविलक्षणबोधत्वपर्याप्ताय आवश्यकता तादृशज्ञानस्य शक्तिज्ञानस्य प्रवर्तकत्वं स्वीक्रियते सर्वत्रपदात् उभयप्रकारः एकः भवति एकैकव्या पुष्पवन्तौ इत्यत्रापि एकशक्त्या एकशक्त्या इत्यर्थः पुष्पवन्तवदेन दिवाकरशास्त्रयोः बोधात्मकविषये इति समीचीनं व्यस्तः अध्ययनः प्रवीणः कार्यक्रमः तथापि अत्यन्तं सुबोधाय